कुम्भेराशयगुम्भसम्भृतवचः सन्दर्भगर्भोल्लसत् टीकाभावविबोधनाय जगतां यस्यावतारोजनी तत्तादृक्षदुरन्तसन्तततपः सन्तानसन्तोषित श्रीकान्तं सुगुणं रघुत्तमगुरुं वन्दे परं देशिकम्। सच्छास्त्रामलभावबोधकिरणैः संवर्धयन्मध्वसत् सिद्धान्ताब्धिमनन्तशिष्यकुमुदव्रातं विकासं नयन्। उद्भूतो रघुवर्यतीर्थजलधेस्तापत्रयं त्रासयन् यस्तं नौमि रघुत्तमाख्यशशिनं श्रीविष्णुपादाश्रयम्। उद्यन्मार्तण्डसङ्काशं दण्डमालाकमण्डलून् धरं कौपेन।